पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। अद्य भाद्रपदमासस्य शुक्लपक्षस्य चतुर्थी। एतत् गणेशस्य जन्मदिनं। देशे सर्वत्र जनाः एतम् उत्सवम् अत्यन्तं वैभवेन आचरन्ति। गृहे गृहे अपि आचरन्ति। ग्रामेषु नगरेषु च सार्वजनिकतया उत्सवरूपेण च आचरन्ति। भोः पश्यत, एतत् पवनस्य गृहम्। एतस्मिन् गृहे सर्वे संस्कृतेन एव सम्भाषणं कुर्वन्ति। एते कथम् उत्सवम् आचरन्ति इति पश्यामः। पवन पवन शीघ्रम् उत्तिष्ठतु, तैलस्नानं करोतु, नूतनवस्त्राणि धारयतु, अनुजामपि उत्थापयतु। शीघ्रम् आगच्छ पवन। अहं स्नानं कृतवान् वा? आगच्छतु आगच्छतु। अनुजा कुत्र अस्ति? सा अपि स्नानं करोति। तैलस्नानं कृतवती वा? आम्, अहमपि कृतवान्। बहु सम्यक् बहु सम्यक्। अद्य गणेशोत्सवः कथमस्ति वदतु। बहु सम्यक् बहु सम्यक्। पवन, आपणं गत्वा क्षीरम् आनय। दधि अपि आवश्यकम्। अवश्यम् आनय। सहने सहने स्नानं समाप्तं वा? आम् अम्ब। आगच्छतु। अम्ब, मम नूतन कङ्कणानि कुत्र अस्ति? अत्रैव अस्ति। अहं देवस्य पुरतः स्थापितवती। धारय। आम्। शीघ्रं पाकशालाम् आगच्छतु। बहूनि कार्याणि सन्ति। अस्तु अम्ब। अम्ब, पवनः आपणतः आगतवान्। अस्तु वा? आम्। सः आम्रतोरणं रचयति। सम्यक् सम्यक्। अम्ब, गणेशः मोदकप्रियः खलु? आम्, मोदकप्रियः सः। अद्य अहमेव मोदकं करोमि। बहु सम्यक्। घृतं, दधि, क्षीरं, शर्करा, मधु अत्र आनयतु। पञ्चामृतं करोमि अहम्। आम्, अस्तु। गणेशस्य पीठम् अहमेव अलङ्करोमि। अलङ्करोतु। रङ्गवल्लीमपि रचयतु। आम्। आगच्छतु। आगच्छतु। पवन, त्वं मन्त्रं वद। सहने, त्वं गीतं गाय। आम्। उदारतमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नदाशुभाशुनाशकं नमामि तं विनायकम्।
धन्यवादः। धन्यवादः। नमो नमः। मम नाम साकेतरामः। गुरुं वन्दे मातृरूपं गुरुं वन्दे पितृरूपं गुरुं वन्दे करुणामयं गुरुं वन्दे सुज्ञानमयं गुरुं वन्दे सिद्धिप्रदं गुरुं वन्दे बुद्धिप्रदं गुरुं वन्दे विमलमतिं गुरुं वन्दे अमलकृतिं। धन्यवादः। नमो नमः। इदानीं रामायणं श्लोकौ गायामि। प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्या जनयद्रामं सर्वलक्षणसंयुतं यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणकथा लोकेषु प्रचरिष्यति। धन्यवादः। हरि ओं नमस्कारः। मम नाम विजयलक्ष्मी मुरलीकृष्णः। अद्य संस्कृतदिनोत्सवः श्रावणमासस्य पूर्णिमा च। आङ्ग्लदिनदर्शिकायाम् आगस्ट् मासस्य 22तमदिनाङ्कः भवति। अद्यैव जनाः यजुरूपकर्म च रक्षाबन्धनम् उत्सवम् आचरन्ति। अहं पञ्चाङ्गविषये किञ्चित् वदामि। तिथिः, वासरः, नक्षत्रं, योगः, करणम् इति 5 अङ्गानि मिलित्वा पञ्चाङ्गम् इति वदन्ति। इदानीम् अहम् अद्यतनपञ्चाङ्गं वदामि, कृपया शृण्वन्तु। कलियुगे 23+150 अस्ति। एतदेव शालिवाहनशके 43+19 अस्ति। अस्य संवत्सरस्य नाम प्लव इति वदति। आयणं तु दक्षिणायनं, ऋतुः वर्षा ऋतुः, मासः श्रावणमासः, पक्षः शुक्लपक्ष इति। अद्य पौर्णमितिथिः, भानुवासरः, धनिष्ठा नक्षत्रं, शोभनं योगः, करणं भवति वृष्टिः, तदनन्तरं भवः, तदनन्तरं बालवः। धन्यवादाः। नमस्ते। मम नाम श्रीविद्या। अहं भारतदेशस्य विषये किञ्चित् वदामि। एषः राष्ट्रियपशुः व्याघ्रः। एषः राष्ट्रियपक्षी मयूरः। एषः अस्माकं ध्वजः। उपरि केसरवर्णः, मध्ये श्वेतवर्णः, अधः हरितवर्णः। एतत् राष्ट्रियपुष्पं पाटलवर्णे अस्ति। एतत् राष्ट्रियफलम् आम्रं। मह्यं बहु रोचते। एषा राष्ट्रियक्रीडा यष्टिकन्दुकक्रीडा। एषा गङ्गा राष्ट्रियनदी। एतत् राष्ट्रियमुद्राचिह्नम् अशोकम्। एषः राष्ट्रियवृक्षः वटवृक्षः। धन्यवादः। नमस्ते। मम नाम पराशरः। अहं गीतं गायामि। कृष्ण कृष्ण आनन्द दुग्धं पीतं न अम्ब वदसि सत्यं न अम्ब मुखमुद्घाटय हा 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 हा। नमस्ते। मम नाम रङ्गनाथः. Today we will speak about few popular maxims in Sanskrit language. In Sanskrit it is called as Laukika Nyayaha. Let us see few of them here. Laukika Nyayaha. First of all, we'll see Dekali Deepa Nyayaha. Dekali means threshold. A lamp placed on the threshold sets light to the inside as well as to the outside. When it is possible to achieve
two results by doing one work, or when a single word is having Anvaya in two places. This maxim is cited. The name of the Lord in Thirukkovilur temple in Tamil Nadu is Degaleesan. He grants his devotees the worldly pleasures in this sanchara and also eternal pleasure in moksha. So, he is called as Degaleesan, who can give both the happiness. Secondly, Guda Jivha Jivakaha Nyayaha. Before giving a bitter medicine to a child, a little bit of jaggery is smeared on his tongue. The child takes the medicine under the notion that it is sweet. Before it realizes that the medicine is after all bitter, he would have consumed it. This maxim is quoted when a person is tempted with some incentive and persuaded to do a good thing. Meritorious acts like worshipping of God are said to bring a lot of good results. But all those results are not realized at once. The idea here is to persuade people to be religious. So mostly the Falashruti, that is called in Sanskrit, is heard at the end of the Srotras, is to be interpreted according to Guda Jivha Nyayaha. That is why our gurus and acharyas describe Lord Rama and Krishna as they will grant all our boons. But our goal should be to obtain eternal bliss, moksha, where we can serve Him. Another thing is Shaka Chandra Nyayaha. It is auspicious to have the darshan of moon on the third day of a new moon. But generally it is not visible clearly. So a person who has sighted the moon wishes to show his wife. For that, he would show two branches of a tree at first and say, "See the branches," and then he will show the moon in between them, even though the moon is in the sky. Likewise, when you want to discuss a very difficult subject, first it can be started with known facts. For this maxim is cited. Dhanyavadaha. नमो नमः मम नाम श्रवन्ति अहं स्वातन्त्र्ययोधः बालगङ्गाधरतिलकस्य विषये गौरवेण वदामि स्वराज्यम् अस्माकं जन्मसिद्धः अधिकारः इति मन्त्रस्य समुद्घोषकः अस्ति बालगङ्गाधरतिलकः एतस्य पिता गङ्गाधररावः माता च पार्वतीबाई वार्तापत्राणां प्रकाशनं सम्पादनं च कृत्वा तिलकः देशसेवां कृतवान् वारं वारं कारागृहे निक्षिप्तः अपि सः देशसेवां न त्यक्तवान् न केवलं पत्राणां सम्पादने च अपि तु गणिते संस्कृते च सः पण्डितः आसीत् 1920 तमे वर्षे एषः दिवङ्गतः धन्यवादः नमस्ते मम नाम पराशरः अहं गीतां गायामि आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे अस्ति का धेनुः अम्बा ओ धेनुः अस्ति ऋषभः अस्ति अम्बा ओ अम्बा अच्च अम्बा रत्त अम्बा सर्वत्र अम्बा ओ
क्षेत्रे अस्ति एकः अजः बाबो अजः अस्ति यजा च अस्ति बाबा बाबा बो बाबा अत्र बाबा तत्र बाबा बाबा सर्वत्र बाबा बाबा बो आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे अस्ति श्वेतः बिडालः म्याव् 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 क्षेत्रे अस्ति श्वेतबिडालः म्याव् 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 वत्रं म्याव् म्याव् तत्रं म्याव् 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 सर्वत्र म्याव् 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 आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे अस्ति चपलवानः क्षेत्रे अस्ति चपलवानः अत्र तत्र सर्वत्र आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे अस्ति कृष्णमूषकः चो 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 क्षेत्रे अस्ति कृष्णमूषकः चो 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 चूचो अत्र चूचो तत्र चो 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 सर्वत्र चो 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 नमस्ते नमो नमः मम नाम चोक्षा मम अनुजः जिताक्षा अहं फलानि नामानि वदामि नाम किं द्राक्षाफलं नाम किं मधुकर्कटिफलं नाम किं कदलीफलं नाम किं नारंगफलं नाम किं सेवफलं नाम किं दाडिमफलं आम्रफलं नाम किं कलिङ्गफलं धन्यवादः नमस्ते मम नाम श्री अहं कथां वदामि कथायाः नाम पायसं पिबामः पायसं पिबामः वा माचारस्य महती आशा अहं पायसम् इच्छामि किं करोमि मित्रं वदामि मित्राणि सूचयन्ति सर्वे सन्नद्धाः भवन्ति माचारः किं करोति मार्जारः पृच्छति पायसं कसामः इति धेनुः वदति आम् शुकः वदति आम् काकः वदति आम् पिपीलिका वदति आम् शुनकः वदति आम् शुकः तण्डुलान् आनयति काकः काष्ठानि आनयति शुनकः पात्रम् आनयति पिपीलिका शर्कराम् आनयति धेनुः क्षीरं ददाति सर्वे मिलित्वा पायसं पसन्ति सर्वे सम्यक् पिबन्ति गायन्ति नृत्यति सहयोगेन कार्यं सिद्धिः धन्यवादः मम नाम अमूल्य अहम् एकश्लोकी रामायणं गायामि आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणं धन्यवादः मम नाम पराशरः अहं गीतां गायामि मम 10 अङ्गुल्य 2 मम नेत्रे एकाधिकनासिका 2 मम कर्णौ भगवदन्तः एकः जिह्वा एकं वदनं देवकीर्तनाय नमस्ते
नमो नमः। मम नाम चोक्षा। अहं बेङ्गळूरुनगरे वसामि। अहं श्रीवाणी विद्यालये पठामि। मम माता नन्दना, मम पिता नरसिंहन्, मम अनुजः जिताक्षा। रक्तपुष्पम् आनय गणेशाय समर्पय, श्वेतपुष्पम् आनय शारदायै अर्पय, नीलपुष्पम् आहर नारायणाय उपहर, सुवर्णपुष्पम् आहर सदाशिवाय उपहर। धन्यवादः। नमो नमः। संस्कृतकार्यक्रमाय सर्वेषां स्वागतम्। संस्कृतदिनोत्सवस्य शुभकामनाः। इतिहासौ द्वौ, रामायणं महाभारतं च। अद्यतनवैशिष्ट्यं रामायणे विद्यमानानां पत्रवाहनमुद्राणां विषये एव। रामायणे विद्यमानानां पत्रवाहनमुद्राणां वा? आम्, भारतपत्रवाहनेन रामायणे प्रमुखघटनाः वर्णयन्त्यः 11 मुद्राः विमुक्ताः। सेप्टेम्बर् 22 सप्तदशोत्तर-2000 विमुक्ताः। बालकाण्डे एषः प्रसङ्गः सीतास्वयंवरतः भवति। जनकः विश्वामित्रं प्रति वदति, यद्यस्य धनुषः रामः आरोपणं कुर्याद् अहं सीतां रामाय दद्याम् इति। धर्मात्मा रामः शिवधनुः सलीलमिव आरोपयति। साक्षात् भगवान् विष्णुः खलु। अयोध्याकाण्डे एषः प्रसङ्गः भवति। कैकेय्याः इच्छापूरणार्थं धर्मबन्धनेन बद्धः राजा दशरथः सत्यप्रतिज्ञया अतिप्रियं पुत्रं रामं राज्यात् विवासयति। एषः प्रसङ्गः अयोध्याकाण्डे एव। अयोध्यानिवासिनात् परं वनं गच्छन् रामः शृङ्गवेरपुरे निषादम् अधिपतिं गुहं मिलति। रामस्य आत्मसमः सखा गुहः। एकां रात्रिं रामः सीतालक्ष्मणाभ्यां सह यापयति। अग्रिमदिने गुहः रामसीतालक्ष्मणान् नदीं तारयितुं साहाय्यं करोति। दशरथे स्वर्गं गते वसिष्ठप्रधानैः ब्राह्मणैः राजसिंहासनाय अनुमोदितो अपि भरतः राज्यं न ऐच्छत्। सः रामं प्रसादयितुं वनम् अगच्छत्। भरतः चित्रकूटं गत्वा भ्रातरं रामम् एवं वदति, भवान् एव अयोध्यायाः धर्मतत्त्वज्ञः राजा इति। तत्र रामाय राज्यं ददाति। परन्तु रामः पितृवाक्यपालनात् राज्यं न स्वीकरोति। रामः तस्य पादुके भरताय ददाति। भरतः पादुके रामात् स्वीकृत्य नन्दिग्रामे रामस्य प्रतिनिधिः भूत्वा राज्यं पालयति। एषः प्रसङ्गः अत्र प्रदर्शयति। रामे कीदृशः भातृवात्सल्यभावः भरतस्य? रामः रावणेन ह्रियमाणां सीतां राक्षसेन छिन्नपक्षं गृध्रं जटायुं पश्यति। एषः प्रसङ्गः अपि अरण्यकाण्डतः। शबरी रामं मोक्षाय 12 वर्षं प्रतीक्षां करोति। यदा रामलक्ष्मणौ शबर्याः रम्यम् आश्रमम् आगच्छतः तदा शबरी रामलक्ष्मणौ यथाविधि तथा सेवां करोति। शबरी रामं प्रति बदरफलानि ददाति। सुन्दरकाण्डतः एषः प्रसङ्गः। हनुमान् अशोकवनिकायां सीतामातरम् अन्विष्यन् सीतामातुः दर्शनं कृत्वा ततः रामस्य अङ्गुलीयकं सीतामात्रे ददाति। रामः सेतुनिर्माणे साहाय्यं कुर्वते चिक्रोढाय अनुग्रहणं ददाति। एषः प्रसङ्गः युद्धकाण्डतः भवति। हनुमान् मृतसञ्जीवनीं
महौषधीं विचेतसोः रामलक्ष्मणौ उपशमनाय नयति। एषः प्रसङ्गः अपि युद्धकाण्डतः भवति। गन्धर्वाप्सरसां सङ्घां दृष्ट्वा युद्धमनुपमं गगनं गगनाकारं सागरसागरोपमः राम रावणयोर्युद्धं राम रावणयोरिव। घोरयुद्धस्य अनन्तरं रामः रावणस्य वधं करोति। रामः रावणं हत्वा अयोध्याम् आगम्य भरततः राज्यं स्वीकृत्य मङ्गलपूर्वकं पट्टाभिषिक्तः अनन्तरं 10 वर्षसहस्राणि राज्यम् अकारयत्। रामायणकाव्यं केवलम् अस्माकं भारते एव न, अपि तु विदेशे अपि महत् प्रसारं प्राप्नोत्। इदानीं विदेशे विद्यमानाः रामायणपत्रवाहनस्य मुद्राः द्रष्टुम् उद्युक्ताः वा? आगच्छन्तु। इण्डोनेशियातः एताः मुद्राः भिन्नभिन्नवर्षे विमुक्ताः। थैलाण्ड्तः, लाहोसतः, कम्बोजदेशतः, जेक् रिपब्लिक्तः एताः मुद्राः भिन्नभिन्नवर्षे विमुक्ताः। रामः, सीता, जटायुः, मारीचः, हनुमान् च सन्ति। थैलाण्ड्तः 1420तमे वर्षे एतां मुद्रां विमुक्तवान्। एषा मुद्रा तु विशिष्टा। किम् इति भवन्तः ऊहन्ते वा? हनुमान् रामं तस्य मुखे रक्षणं करोति। कीदृशः भावः थैलाण्ड्तः? अद्भुतभावं किल? सर्वदा देवः भक्तान् रक्षणं करोति। अत्र तु भक्त हनुमान् रामस्य रक्षणं करोति। सर्वे अपि भवतां गृहे एव एतस्य विषये सन्तोषम् अनुभूतवन्तः इति मन्यामहे। धन्यवादः। नमो नमः। मम नाम श्रवन्ती। अहम् एकं सुभाषितं गायामि। स्वगृहे पूज्यते मूर्खः, स्वग्रामे पूज्यते प्रभुः, स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। A fool is honored in his own house. A landlord is honored in his own village. A king is honored in his own country, and a scholar is honored everywhere. धन्यवादः। मम नाम आत्मजा। इदानीं मम दिनचर्यां वदामि। अहं प्रातः 5 उत्तिष्ठामि, करदर्शनं करोमि, भूदेवी नमामि, दन्तधावनं करोमि, 5:30 स्नानं करोमि, दीपज्वालनं करोमि, देवं जननीं जनकं च नमामि, योगासनं करोमि, 6 पाठां पठामि, 7 अहं गायामि, 8 अल्पाहारं खादामि, 9 शङ्करद्वारा कक्षायां पाठां शृणोमि, पठामि, लिखामि च, 3 गृहपाठं लिखामि, 5 दुग्धं पिबामि, अनन्तरं क्रीडामि, 8 भोजनं करोमि, 9 निद्रां करोमि। धन्यवादः। नमस्ते, मम नाम अद्वैत। अहम् एकं शिशुगीतं गायामि। एकम् आगच्छ, द्वे स्वागतं, 3 उपविश, 4 कुशलं किं, 5 काशेष, 6 कृपया वद, 7 दुग्धं पिब, 8 पुनर्मिलामः, 9 नमस्ते, 10 राम राम
धन्यवादः। मम नाम सुहन। अहं षट् रससे विषयः वदामि। गुडस्य रसः मधुरः, मरीचिकायाः रसः कटुः, धन्याकस्य रसः कषायः, मेथिकायाः रसः तिक्तः, लवणस्य रसः लवणः, जम्बीरस्य रसः अम्लः। धन्यवादः। हरि ओम्, नमस्कार। मम नाम विजयलक्ष्मी मुरळीकृष्णः। संस्कृतलौकिकन्यायः अर्थम् आङ्ग्लभाषया वदामि। अन्धगजन्यायः। A few blind men wanted to know what a elephant looked like. They went near to elephant. One fellow touched the trunk of the elephant and felt it was like a banana stem. So he told it was like a banana stem. And another one waved the center part of the elephant and told it was like a wall. Third one touched the ear of the elephant and told it was like a winnowing basket. Thus they started arguing among themselves. Like this, if people get into argument without knowing the subject fully, then this maxim is quoted, Andhagaja Nyayah. In Sanskrit, Pratyekam Janaha Kevalam Swasya Katanam Vadanasti Anyat Kimapi Nishkarsham Pradama Tatahana Jayamanam Asti Iti Tadrishah Prasangam Yatra Asti Tatra Andhagaja Nyayah Prayuktam Shakyah. धन्यवादः। नमस्ते, मम नाम नीता सर्वैया। अहम् एका कथां वदामि। एकः धनिकः, तस्य विशालगृहम्, अपारम् ऐश्वर्यं, किन्तु सुखं नास्ति, सर्वदा चिन्ता। तस्य गृहस्य पार्श्वे एकस्य निर्धनस्य कुटीरं, तत् जीर्णं। निर्धनस्य गृहे धनं नास्ति, प्रतिदिनं भोजनं नास्ति। एकः मध्याह्नः निर्धनस्य भोजनं नास्ति, तथापि सः सन्तोषेण गायति। एतत् धनिकः शृणोति। सः पृच्छति, भवतः धनं नास्ति, भोजनं नास्ति, तथापि सः सन्तोषः अस्ति। मम धनम् अस्ति, ऐश्वर्यम् अस्ति, तथापि सन्तोषः नास्ति। एतत् किमर्थम् इति? तदा निर्धनः वदति, महोदय, एषः वसन्तकालः, सर्वत्र सौन्दर्यम्, अहं तत् पश्यामि, गायामि, यत् अस्ति तत् पश्यामि, अतः सन्तोषेण गायामि। भवान् यत् नास्ति तत् पश्यति। एवं निर्धनस्य वचः श्रुत्वा धनिकः प्राकृतिकं सौन्दर्यम् अनुभवन् चिन्तां त्यक्तवान्। धन्यवादः। नमो नमः। मम नाम श्रवन्ती। इदानीम् अहम् एकं शिशुगीतं गायामि। मम दश अङ्गुल्याः द्वे मम नेत्रे, एकदीर्घनासिका द्वौ मम कर्णौ, बहवः दन्ताः, एकः जिह्वा, एकं वदनं देवकीर्तनाय। अवयवाः वदामि। शिरः हेड्, केशः हेड्, ललाटं forehead, नेत्रम् eyes, कर्णः ear, नासिका nose, वदनं mouth, उदरं stomach, हस्तः hand, अङ्गुल्यः fingers, पादः leg। धन्यवादः। नमस्ते,
मम नाम श्री। अहं रामायणं श्लोकं वदामि। सुन्दरे सुन्दरो रामः, सुन्दरे सुन्दरी कथा, सुन्दरे सुन्दरी सीता, सुन्दरे सुन्दरं वनं, सुन्दरे सुन्दरं काव्यं, सुन्दरे सुन्दरः कपिः, सुन्दरे सुन्दरं मन्त्रं, सुन्दरे किं न सुन्दरम्। धन्यवादः। नमः, मम नाम अमूल्या। अहं सुषुगीतं गायामि। एकः शृगालः वनं गच्छति, स वनं गच्छति, पिपासा तस्य बुभुक्षया वनं गच्छति, स वनं गच्छति, तत्र गच्छति किमपि न लभते, स इतोपि गच्छति किमपि न लभते, श्रान्तः जायते कि न जायते, तस्य श्रान्तः जायते कि न जायते, किं च करोति सः किं च करोति, किं च करोति सः किं च करोति, वामतः पश्यति, दक्षिणतः पश्यति, अग्रतः पश्यति, पृष्ठतः पश्यति, वामतः पश्यति, दक्षिणतः पश्यति, अग्रतः पश्यति, पृष्ठतः पश्यति, स्वेदः जायते तृषा जायते, तस्य स्वेदः जायते तृषा जायते, किं च पश्यति सः किं च पश्यति, किं च पश्यति सः किं च पश्यति, पश्यति द्राक्षलता, सः पश्यति द्राक्षफलं, पश्यति द्राक्षलता, सः पश्यति द्राक्षफलम्, उपरि उपरि लतासु दृश्यते च तत्फलम्, उपरि उपरि लतासु दृश्यते च तत्फलम्, अनुक्षणं तन्मुखे रसः जायते, अनुक्षणं तन्मुखे रसः जायते, किं च करोति सः किं च करोति, किं च करोति सः किं च करोति, एकवारम् उत्पतति, द्विवारम् उत्पतति, त्रिवारम् उत्पतति, पुनः पुनः उत्पतति, एकवारम् उत्पतति, द्विवारम् उत्पतति, त्रिवारम् उत्पतति, पुनः पुनः उत्पतति, स्वेदः जायते श्रमः जायते, तस्य स्वेदः जायते श्रमः जायते, किं कथयति सः किं कथयति, किं कथयति सः किं कथयति, आम्लं द्राक्षफलम्, आम्लं द्राक्षफलम्, आम्लं द्राक्षफलम्, आम्लं द्राक्षफलम्, इत्येवं कथयति भामलायते, इत्येवं कथयति भामलायते। धन्यवादः। रक्षाबन्धनम् एकः धार्मिक उत्सवः अस्ति। अद्य श्रावण मासस्य पूर्णिमायाम् अयम् उत्सवः वर्तते। अहं मम अनुजस्य दक्षिणहस्ते रक्षासूत्रं बध्नामि। अहं मम अनुजस्य मस्तके तिलकं धारयामि। अहं मधुरं ददामि। मम अनुजः उपहारवस्तूनि मम कृते ददाति। धन्यवादः।
धन्यवादः। मम नाम चोक्षा, मम अनुजः जिताक्ष। नमो नमः। मम नाम साकेतरामः। एकम् आगच्छ, द्वे स्वागतं, त्रीणि उपविश, चत्वारि कुशलं किम्? पञ्च कः विशेषः? षट् कृपया वद। सप्त दुग्धं पिब। अष्ट पुनर्मिलाम। नव नमस्ते। दश राम धन्यवादः। नमस्ते, मम नाम पलाशरः। रक्तवर्णः, पीतवर्णः, श्वेतवर्णः, कृष्णवर्णः, नीलवर्णः। नमस्ते। मम नाम श्रिया। रामः याति सीतया सह कुत्र सह याति सरयुनदीं कृष्णः याति राधया सह कुत्र सह याति यमुना नदीं विठलः याति रुक्मिण्या सह कुत्र सह याति चन्द्रभागां धन्यवादः। नमो नमः। मम नाम साकेतरामः। एकः वृद्धः आसीत्। सः क्षुधितः अभवत्। समीपे एकः आम्रवृक्षः आसीत्। वृद्धः आम्रवृक्षस्य समीपम् अगच्छत्। वृक्षे बहूनि फलानि अपश्यत्। सः अचिन्तयत्, अहं वृद्धः, मम शरीरे शक्तिः नास्ति। वृक्षः उन्नतः अस्ति। कथम् उपरि गच्छामि? कथं फलं प्राप्नोमि इति। वृक्षस्य उपरि वानराः आसन्। वृद्धः एकम् उपायम् अकरोत्। सः पाषाणखण्डान् स्वीकृत्य अक्षिपन्। वानराः कुपिताः अभवन्। ते फलानि अक्षिपन्। वृद्धः तानि फलानि स्वीकृत्य सन्तोषेण अखादत्। धन्यवादः। कृष्ण आम् अम्ब, दुग्धं पीतं न अम्ब, वदसे असत्यं न अम्ब, मुखमुद्घाटय हा हा हा। कृष्ण आम् अम्ब, दधिजम् अशितं न अम्ब, वदसे असत्यं न अम्ब, मुखमुद्घाटय हा हा। कृष्ण आम् अम्ब, मुत्तिकभुक्त न अम्ब, वदसे असत्यं न अम्ब, मुखमुद्घाटय हा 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 हा। मम नाम चोक्षा, मम अनुजः जिताक्ष। धन्यवादः। नमस्ते, मम नाम अर्जुनः। नमस्ते, मम नाम श्रीनाथः। मित्रयोः सम्भाषणम्। नमस्ते वयस्य, कथमस्ति भवान्? नमस्ते मित्र, सम्यक् अस्मि। को विशेषः? मित्र,
स्वः श्रीकृष्णस्य जयन्ती उत्सवः। मित्र, कः एषः श्रीकृष्णः? अरुण, श्रीकृष्णः जगतः गुरुः। तस्य जन्मस्थानं किम्? तस्य जन्मस्थानं मथुरायां कारागृहं। किं कारागृहे जातः श्रीकृष्णः? तस्य मातापितरौ कौ? श्रीकृष्णस्य जननी देवकी, जनकः वसुदेवः, अत एव तं वासुदेव इति कथयन्ति। देवकी वसुदेवौ केन अपराधेन कारागृहे प्रापयत्? कथं? श्रीकृष्णस्य मातुलः कंसः। सः भगिनीं विवाहानन्तरं श्वशुरगृहं प्रीत्या नयति स्म। तदा आकाशवाणी श्रुता, अस्याः अष्टमगर्भेण तव मरणं भविष्यति इति। वाणीं श्रुत्वा क्रुद्धः कंसः वसुदेवदेवक्यौ कारागृहात् प्रापयत्। कथं वसुदेवदेवकी च कारागृहात् विमुक्तौ? जातमात्रस्य तस्य दिव्यशिशोः प्रभावेन। अहो महात्म्यं श्रीकृष्णः! कथम् एतत् शक्यं भवति? श्रीकृष्णः विष्णोरवतारः। दैत्यहननाय एव एषः भुवम् अवतीर्णः। तस्य दया अपारा। अवश्यं ज्ञातव्यं तस्य दयया महात्म्यं किल? सत्यम्, अवगन्तव्यमेव। अस्य श्रीकृष्णस्य दयया किं न साध्यते? किं साध्यते इति भवान् एव वदतु। तस्य दयया मूकः वाचालो भवति, पङ्गुः अपि गिरिम् आरोहति। अतः एव श्रीकृष्णः पूज्यो भवति। किं न श्रुतः भवता अयं श्लोकः? मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। मिहिर, श्रीकृष्णः किमर्थं भूतलम् अवतीर्णः? वयस्य शृणु। द्वापरयुगे कंसचारूरादयः लोककण्टकाः दुर्जनाः सज्जनान् पीडयन्ति स्म। तेषां विनाशाय जगदिताय च श्रीकृष्णः अवतीर्णः। अपि च श्रीकृष्णः सनातनधर्मस्य संरक्षकः अस्ति। अतः वयं सर्वे धर्ममार्गम् अनुसरामः। श्रीकृष्णः कदा अवतीर्णः? श्रीकृष्णः द्वापरयुगे श्रावणमासे कृष्णपक्षे अष्टम्यां रोहिणीनक्षत्रे अवतीर्णः। सः सनातनधर्मस्य आधारपुरुषः। अत एव प्रतिवत्सरं जगति जनाः सर्वत्र तस्मिन् दिने श्रीकृष्ण जन्मोत्सवम् आचरन्ति। श्रीकृष्णाय नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। धन्यवादः। नमस्ते, मम नाम हरिहरः। अहम् एकां कथां कथयामि। आपदि मित्रं मित्रम्। एकः मूषकः वृक्षे सञ्चरति। वृक्षस्य अधः एकः सिंहः सुप्तः अस्ति। कष्टम्। मूषकः सिंहस्य उपरि पतति। सिंहः क्रोधः भवति। मूषकः क्षमा याचति। सिंहः मूषकं मोचयति। एकदा सिंहः जाले पतति। सिंहः दीनं विलपति। मूषकः जालं दन्तैः कृन्तति। सिंहः जालात् मुक्तः। सः मूषकं कृतज्ञतां प्रकाशयति। अत एव उच्यते आपदि मित्रं मित्रम् इति। धन्यवादः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।